सुखं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्। ॐ शान्ति शान्ति शान्ति। दीक्षाम्याख्या श्यामः वर्णस्वरः मात्राबलं सामसन्धानः पूर्वरूपम् उत्तरागणरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामगाधगुंहिताः जयेममेतामगाधगुंहिता व्याख्याता वेद सन्दीयते प्रजया वसुभिः ब्रह्मवच्चसेन अन्नायेन समाभगप्रविशस्व तस्मिन् सहस्रशाखे निपकाकं तयुमृजे स्वाहा यदा प्रवदायन्ति यदा भासा अहर्जनम् एवं मां ब्रह्मचारिणः लादरायन्तु सर्वदा स्वाहा प्रतिवेशोऽसि प्रमावाहि प्रमावद्यस्वा अग्निः मुखा इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिषं श्रीमगीयन्ते भूरिति वारुषः भुव इति सामानि सुवरिति यजोवंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदामहीयन्ते स्मवाभ्यो श्रावयेत् श्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति सहस्राणि सगुंसन्ति ओमित्यध्वर्योर्प्रतिगृह्णं प्रतिगृह्णाति ओमिति ब्रह्मा वृतौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नः ब्रह्मोपापन्न तदा तत्र वद्धेताः अदाव्याख्यादेषु ये तत्र ब्राह्मणाः संवर्धिनः युक्ताः युक्ताः अलुक्षाधर्मकामास्युः यथा तेषु वर्धेरन्य तथा तेषु वर्धेताः एष आदेशः एष उपदेशः एषा वेदो उपनिषत्।